मूर्तित्वे परिकल्पितश्च जागृतो वर्त्मा पुनर्जन्मनाम आत्मेत्यात्मविदां क्रतुश्चेजतां भर्तामर ज्योतिषां लोकानां प्रलयोद्भवस्थिति विभुश्चानेकधा यश्रुतो वाचं नः सदधात्वनेक किरणस्त्रैलोक्यदीपो रविः। सदाशिवसमारम्भां शंकराचार्यमध्यमां अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमस्ते भाई साध्यक्षाय। सभायाम् अस्याम् अध्यक्षरूपेण उपस्थितानाम् अध्यक्षरूपेण अत्र सभायाम् उपस्थिताः सन्ति प्रफुल्लदत्तकुलकर्णी महोदयाः, महाविद्यालयस्य प्राचार्याः, एवञ्च महाविद्यालयस्य संस्कृतविभागप्रमुखा कल्पना आठले महोदया, विभागीयप्राध्यापकः जयन्त अभ्यङ्कर महोदया, तथा च स्नेहा शिवळकर महोदया, श्री हीरालाल शर्मा महोदयः, एवं स्नेहा शिवळकर महोदया, एवं प्रयां सह छात्राः सर्वेषामपि कार्यक्रमेस्मिन् स्वागतम्। महदिदं प्रमोदस्थानं यदद्य गोप्ते जोगलेकर महाविद्यालयेन संस्कृतदिवससमारोहः महता उत्साहेन अत्र आचरितः इति आयोजितः इति। उत्तमाः कार्यक्रमाः अत्र मया अवलोकिताः। सांस्कृतिक गीत नृत्य कार्यक्रमाः अत्र जाताः। संगीतं नाटकं सद्यः परमानन्ददायकम् इति कथ्यते। अहमपि सांस्कृतिक कार्यक्रमेषु आसक्तः भवामि, अतः अहम् अद्य अत्यन्तम् आनन्दितः। मधुरभूतकाले प्रवासः इति सर्वदा आनन्ददायकः विषयः भवति। अहम् अद्य मम महाविद्यालयकालं स्मृतवान्, अतः तदर्थं छात्राः सर्वे अभिनन्दनार्हाः। सर्वेभ्यः धन्यवादान् अहं समर्पयामि। जो गोक्टे जोगलेकर महाविद्यालयस्य महान् इतिहासः वर्तते। शिक्षणक्षेत्रे महान् तपः महाविद्यालयेन कृतः, महाविद्यालयस्य प्राध्यापकैः कृतः वर्तते। अत्र कोकणक्षेत्रे शिक्षणस्य वर्धनार्थम् अतः एतादृशे महाविद्यालये अद्य आगत्य तद्यस्कमाध्यमेन सम्प्राप्य अहं धन्यताम् अनुभवामि, अत्यन्तम् आनन्दम् अनुभवामि। अतः आयोजकेभ्यः आदौ धन्यवादान् वितीर्य किञ्चित् भवतां पुरस्तात् यथामति प्रस्तोतुमिच्छामि। संस्कृतदिवससन्दर्भे अयं कार्यक्रमः आयोजितः इति कृत्वा संस्कृतस्य महात्म्यविषये यथामति मम विचारान् अत्र भवतां पुरस्तात् प्रकटयितुम् इच्छामि। मम भाषणम् अथवा उद्बोधनं यदस्ति तद् छात्राणां कृते वर्तते, अतः ज्ञातविषयाणां चर्वणं किञ्चित् भवितुम् अर्हति, तदर्थम् अहं क्षन्तव्यः। सर्वत्र अधुना देशे संस्कृतस्य प्रासंगिकतायाः चर्चा दृश्यते। अधुना इति न, सर्वदापि बहुभ्यः वर्षेभ्यः प्रासंगिकतायाः चर्चा एवं संस्कृतं विज्ञानम् इति विषये चर्चा, संस्कृतं विज्ञानम् उत न इति विषये चर्चा दृश्यते। वस्तुतः वयं सर्वे संस्कृतज्ञाः
एतत् प्रासंगिकताम् अत्र प्रतिपादयितुम् अथवा संस्कृतं विज्ञानम् इति प्रतिपादयितुमेव सर्वदा समयं यापयामः। बहिस्तात् ये संस्कृतज्ञाः न भवन्ति ते प्रश्नान् उपस्थापयन्ति, वयं तस्य उत्तरं दद्मः। एवं रूपेण सर्वत्र चर्चा दृश्यते। वस्तुतः योग्या एव चर्चा, परन्तु परम्परा अनन्तरं प्रासंगिकता इति विषये मम मतं किञ्चित् अत्र अहम् उपस्थापयितुम् इच्छामि। वस्तुतः बहुधा केचन विचाराः, केचन विषयाः अस्माकं संस्कृतसाहित्ये एवं दृश्यन्ते, दृष्ट्वा कदाचित् एवं भासते यत् एते विषयाः अधुना कालबाह्याः अथवा प्रासंगिकाः न सन्ति, अतः एतेषाम् अध्ययनं मास्तु, एतेषां पाठनं मास्तु, एतेषां विषये चर्चा मास्तु इति। परन्तु अस्माभिः एतद् अवगन्तव्यं यत् संस्कृतं नित्यं शास्त्रं वर्तते, एतत् सर्वदा प्रासंगिकं भवति। अस्माकं जीवनकालः केवलं षष्टिः अथवा सप्ततिः वर्षाणि, तदभ्यन्तरे अस्माभिः एतत् सर्वं संस्कृतम् एतत् अयं विषयः कालबाह्यः, अयं विषयः अनुपयुक्तः इत्यादि निर्णयं वयं कर्तुं न शक्नुमः। अयं केवलम् अल्पः कालः अस्माकं षष्टिसप्ततिवर्षात्मकः। कदाचित् कालबाह्यः विषयः अकस्मात् प्रासङ्गिकः भवति। उत्तमम् उदाहरणं कोरोना काले अस्माभिः दृष्टम्। बहवः अस्माकं प्राचीनाः विषयाः, अस्माकं परम्पराः, कालबाह्याः परम्पराः इत्यादि अस्माकं जनाः एव वदन्ति स्म, परन्तु सायं सूर्यास्तसमये ये विषयाः प्रासङ्गिकाः नासन् ते अनन्तरदिनस्य सूर्योदयसमये प्रासङ्गिकाः अभवन्। तत् ते के विषयाः इति अहम् अत्र चर्चां न करोमि, भवन्तः सर्वं जानन्ति एव। अस्माकं परम्परायां ये विषयाः वर्णिताः आसन् ते सर्वे विषयाः प्रासङ्गिकाः अभवन्। ते अत्यन्तं वैज्ञानिकाः इति वैद्याः वक्तुम् आरम्भं कृतवन्तः। अतः अस्माभिः स्वयमेव अयं विषयः प्रासङ्गिकः, अयम् अप्रासङ्गिकः, अयम् अनुपयुक्तः इत्यादि अस्माभिः निर्णयः न स्वीकरणीयः। अस्माभिः अस्माकं परम्परायाः रक्षणं नितराम् अवश्यम् अस्माभिः कर्तव्यं, यतोहि वयं न जानीमः अग्रे 200 वर्षानन्तरं कदाचित् एते विचाराः प्रासङ्गिकाः भवेयुः, वयम् अद्य पठन्तः स्मः ते विषयाः प्रासङ्गिकाः भवेयुः, अथवा पूर्वं कोऽपि प्राचीनः विषयः अप्रासङ्गिकः इति त्यक्तः विषयः पुनः अद्य प्रासङ्गिकः भवेत्। अतः अस्माभिः श्रद्धया अस्माकं परम्परायाः रक्षणं, शास्त्रस्य रक्षणं करणीयम्। एतदस्माकं दायित्वमिति विचिन्त्य, दायित्वमिति मत्वा अस्माभिः एतस्य अध्ययनं करणीयमस्ति। तर्हि प्रश्नः उदेति, तर्हि किं प्रासङ्गिकतायाः विचारः किम् अनुचितः, किम् अयं विचारः न करणीयः? तर्हि करणीय एव, यतोहि सर्वेषां सर्व स्वीकार्यता यदि संस्कृतस्य भवेत् चेत् परम्परायाः रक्षणमपि करणीयम् एकेन समूहेन, अन्यसमूहेन प्रासङ्गिकतायाः विषये अपि चिन्तनीयम्, अन्यसमूहे तृतीयसमूहेन विज्ञानविषयकं चिन्तनमपि करणीयम्। सर्वम् एकदैव स्वीकृत्य अस्माभिः गन्तव्यं भवति, तदानीमेव संस्कृतस्य विकासः सुकरः भवेत् इति मे मतिः। तर्हि प्रासङ्गिक, यतोहि बहूनां चिन्तनमेवं भवति यदस्तु पुरा संस्कृतस्य महत्त्वम् आसीत् अथवा अग्रे संस्कृतस्य महत्त्वं भविष्यति, नासा एवं वदति, वैज्ञानिकः एवं वदन्ति इति, परन्तु मम किं तत्र, अद्य किं, वर्तमानकाले मम किं प्रयोजनम् इति कदाचित् प्रश्नः अस्माकं पुरतः भवति बहूनां, यतोहि सर्वे समानमनस्काः न भवन्ति, मुण्डे मुण्डे मतिर्भिन्ना इति खलु वचनम्। अतः प्रासङ्गिकतायाः विषये अपि चिन्तनीयं। तर्हि एतस्मिन् समये कीदृशं चिन्तनं
करणीयम् अस्माभिः बलात् कमपि विषयं स्वीकृत्य अयं प्रासंगिकः एव इति वयं कदाचित् आग्रहं कुर्मः बलात् आनीय अयं विषयः प्रासंगिकः इति तथा अस्माभिः न कर्तव्यं वस्तुतः अस्माभिः किञ्चित् विचिन्त्य अत्र कार्यं करणीयं वस्तुतः अस्माकं शास्त्रे ग्रन्थेषु भूकंप विषयिणी चर्चा मेघानां गर्भधारण एवं वृष्टिः मेघवर्षणं मेघस्य प्रसवः इत्यादि चर्चा पुनश्च भूगर्भ जलस्य चर्चा पुनः वृक्षस्य आयुर्वेद वृक्षायुर्वेदस्य चर्चा इत्यादि अनेके विषयाः प्राचीन नगररचनायाः चर्चा अहं किमर्थम् एतान् विषयान् उच्चरितवान् इत्युक्ते तत्र कारणमस्ति एते ये विषयाः मया अधुना उक्ताः एतेषां विषये शतप्रतिशतं ज्ञानम् आधुनिकविज्ञाने अपि नास्ति अतः यत्र यस्मिन् विषये आधुनिकविज्ञाने शतप्रतिशतम् उत्तरम् अथवा समाधानं नास्ति तस्मिन् विषये अस्माभिः विशेषेण किञ्चित् चिन्तनीयं भवति यतोहि तादृशाः विषयाः एव अस्माभिः प्रासंगिकाः कर्तुं शक्नुवन्ति कथमिति चेत् इदानीं भूकंपः अस्ति मेघगर्भलक्षणं भूगर्भजलविज्ञानं तत्र आधुनिकैः उक्ते सत्यपि बहुधा असत्यं भवति वृष्टिविषये तु सर्वदा तेषां वाणी निष्फला एव दृश्यते बहुधा निष्फला दृश्यते तर्हि किम् अस्माभिः अस्माकं शास्त्रान्तर्गतविषयस्य चर्चा न करणीया तत्र किञ्चित् शोधः न करणीयो वा तर्हि अवश्यं तत्र अस्माभिः प्रवृत्तैः भाव्यं तत्र विशेषेण कार्यं कर्तव्यं तर्हि कथं स्वयम् अस्माभिः किञ्चित् शोधं कृत्वा पश्यतु इदम् मया अन्विष्टमस्ति तर्हि एतत् स्वीक्रियताम् इति समाजस्य पुरतः स्थापयामश्चेत् तस्य तं तत् कोऽपि न गृह्णाति अतः तत् कोऽपि न शृणोति अस्माकं वचनं तर्हि आधुनिकानां साहाय्येन इत्यपि बहुभ्यः वर्षेभ्यः चर्चा श्रूयते मिलित्वा आधुनिकैः सह मिलित्वा करणीयम् इति कथं परन्तु कः मार्गः कथम् आधुनिकैः सह मेलनम् इति तु केनापि नोच्यते तर्हि अस्माभिः एव स्वयं तत्र किञ्चित् चिन्तनं करणीयं कथमिति चेत् आधुनिकानाम् आह्वानं क्रियते चेत् ते तथा समयं दातुं न शक्नुवन्ति अस्माकं कृते एकवारम् आगच्छेयुः द्विवारम् आगच्छेयुः परन्तु तृतीयवारं ते एवं कथयन्ति मम समयः नास्ति इति अतः एतादृशजनानाम् अन्वेषणम् अस्माभिः आदौ कर्तव्यम् अनन्तरं तेषां सविधे अस्माभिः स्वयं गन्तव्यं भवेत् स्वयं तेषां सविधे गत्वा तत्र उपविश्य अस्माभिः तैः सह शोधकार्यम् अनुष्ठेयं तदानीमेव किञ्चित् अस्माभिः उत्तरं प्राप्तुं शक्येत एतत् अध्यापकानां कृते तु न मम वचनं ते तु स्वयं एतादृशं कार्यं कुर्वन्ति एव परन्तु छात्राणां कृते अहं कथयामि विशिष्य कि भवतां पदवी अभ्यासक्रमानन्तरम् एतादृशविषयेषु भवद्भिः प्रवृत्तैः भाव्यमिति पुनश्च संस्कृते विज्ञानम् इति बहूनि पुस्तकानि सन्ति विज्ञानविषयकाणि तत्र अस्माभिः बहवः विचाराः उपस्थापिताः चर्चिताः कदाचित् स्फोरकपत्रेषु अपि तत् संस्थाप्य वयं प्रदर्शिनीमपि स्थापयामः परन्तु सर्वेपि विषयाः वैज्ञानिकाः एव भवन्ति इति नास्ति परन्तु मम एवम् अत्र मतमस्ति यदि यत्किमपि वयं कुर्मः विज्ञानविषये कार्यं कुर्मः अथवा अन्यकलाविषये कार्यं वाणिज्यविषये कार्यं कुर्मः चेदपि चिन्ता नास्ति परन्तु अस्माकं पद्धतिः सा या शोधकरणप्रक्रिया या अस्ति सा वैज्ञानिकी भवेत् विज्ञानविषये चिन्तनं करणीयमिति नास्ति परन्तु यस्मिन् विषये चिन्तनं क्रियते तस्य प्रक्रिया वैज्ञानिकी भवेत् तत् कथं भवद्भिः कृतम् इति इदानीं कोऽपि पृच्छति चेत् सारल्येन भवद्भिः तस्य किं प्रवचनं कर्तुं शक्येत
तथा भवद्भिः सः विषयः उपस्थापनीयः अथवा भवतां साहाय्येन विनापि अन्येन भवता किं कृतं का प्रक्रिया इति तेन यदि अवगतं भवति सः यदि अवगच्छति भवतः साहाय्येन विना एव तर्हि भवतः प्रतिपादितः विषयः वैज्ञानिकः तर्कसम्मतः तर्कयुक्तः इति अस्माभिः कथयितुं शक्यते। अतः एतद् अहं कथयितुम् इच्छामि छात्राणां कृते यत् भवन्तः यत्किमपि कार्यं कुर्वन्ति तत्र एका विशिष्टा पद्धतिः भवतु, रिसर्च् मेथडालजि इति यदुच्यते शोधकार्ये, एवं प्रकारेण तर्कसम्मतं प्रक्रियां तर्कसम्मतप्रक्रियायाः अवलम्बनं कृत्वा कार्ये प्रवृत्तिः भवतु भवताम् इति अहम् अत्र निवेदयितुम् इच्छामि। उत्कृष्टः वस्तुतः भौतविज्ञानविषये, परन्तु भौतिकविज्ञाने बहुधा एवं भवति, दशवर्षेभ्यः पूर्वं प्रतिपादितः तर्कः दशवर्षानन्तरं निष्फलः भवति। पश्यन्तु, अहं ज्योतिषशास्त्रसम्बद्धः अस्मि, प्लूटो इति एकः ग्रहः अस्ति इति स्वयं आधुनिकवैज्ञानिकैः प्रतिपादितम्, अस्माकं शास्त्रज्ञैः नोक्तम् आसीत्, पर अनन्तरम् अधुना ते एव शास्त्रज्ञाः कथयन्ति यत् प्लूटो इति ग्रहः नास्ति। तर्हि मम पितामहः यदा आसीत् अत्र भूमौ तदा प्लूटो आसीत्, तो प्लूटो आसीत् इति मत्वैव सः आजीवनं यापितवान् सः दिवङ्गतश्च, परन्तु अधुना विज्ञानं कथयति यत् सः ग्रहः नासीत् इति। तर्हि तद्द्वारा मम पितामहस्य अन्यायः अभवत् खलु? तर्हि प्लूटो इति ग्रहः नास्ति इति तैः अधुना प्रतिपाद्यते। तर्हि एवं वस्तुतः भवन्तः एवं चिन्तयन्तु, वस्तु शङ्कराचार्यैः तु प्रतिपादितं यत् जगन्मिथ्या इति, सत्यं किमपि नास्ति अत्र इति, परन्तु भौतिकविज्ञाने यद् प्रत्यक्षतया किञ्चित् दर्श्यते तस्य सत्यमिति अस्माभिः अङ्गीकारः क्रियते, यतोहि सः उत्कृष्टः तर्कः भवति। सर्वदा सत्यं नाम उत्कृष्टस्य तर्कस्य एव सत्यमिति अस्माभिः अङ्गीकारः क्रियते। यावत्पर्यन्तं द्वितीयः तदुपरि यः तर्कः नागच्छति तावत्पर्यन्तम् अस्माभिः प्रतिपादितः उत्कृष्टः तर्कः एव सत्यं भवति। अतः आधुनिके विज्ञाने किं भवति, एवं तत्र शोधाः अपि बहवः भवन्ति, अत्र वैज्ञानिकाः निरन्तरं कार्यं कुर्वाणाः भवन्ति, ते वस्तुतः अभिनन्दनार्हाः, अहं दोषारोपणं न करोमि एव। अतः तत्र किं भवति, दशवर्षानन्तरं प्राचीनविषयः अप्रासङ्गिकः भवति, ते कथयन्ति अयं विषयः अधुना नास्ति, अधुना अयं विषयः, पुनः दशवर्षानन्तरं पूर्वमुक्तः विषयः प्रासङ्गिकः नासीत्, अधुना अस्माभिः यद् ज्ञातमस्ति तदेव सत्यम् इति कथयन्ति। तर्हि कदाचित् मनसि शङ्का भवति, तर्हि किं सत्यमिति अस्माभिः मन्तव्यं, किम् असत्यमेव तत् सत्यमिति मत्वा एवं जीवनं यापनीयम्, अथवा सत्यस्य शोधः करणीयः इति। वस्तुतः एतादृशं चिन्तनं येषां मनसि भवति तैः अवश्यं तद्भौतिकविज्ञानं त्यक्त्वा आध्यात्मिकक्षेत्रे कार्यं करणीयं भवति, तदानीमेव सत्यस्य ज्ञानं तेषां भवति। संस्कृते प्रचारार्थं वस्तुतः अधिकाः जनाः अपेक्षिताः, वयं निरर्थक दोषारोपणं कुर्मश्चेत् अस्माकं कार्यं न सिद्ध्यति, अतः एवं समन्वयेन अस्माभिः कार्यं साधनीयं। तत्र आधुनिकानाम् आवश्यकता नास्ति भोः, आधुनिकाः अस्मत् सकाशे नागच्छन्ति, ते किमर्थम् आगच्छेयुः, यतः अस्माभिः स्वयं तेषां सकाशे गन्तव्यं, स्वयं शोधः न करणीयः, तेषां सविधे गत्वा आधुनिकपद्धत्यनुगुणम् अथवा सा प्रक्रिया, भवन्तः किमपि शोधं कुर्वन्ति चेत् ते किं वदन्ति, भवतः प्रोसेस् सैंटिफिक् नास्ति, अथवा पद्धति मेथड्, युवर् मेथड् इस् नाट् सैंटिफिक्, यद्यपि भवान् सम्यक् प्रतिपादितवान् परन्तु प्रक्रियां दर्शयितुं भवान् असमर्थः, अतः भवतः एतस्य शोधस्य महत्त्वं नास्ति इति आधुनिकाः कथयन्ति। अतः अस्माभिः तैः सह मिलित्वा तां पद्धतिं ज्ञात्वा एवं प्रक्रियां ज्ञात्वा अस्माभिः कार्यं करणीयं, तदानीम् अस्माभिः किञ्चित् साधयितुं शक्येत।
संस्कृते कार्यं कर्तुम् अधिकाः जनाः अपेक्षन्ते। वयं सर्वदा क्वालिटी क्वालिटी इति वदामः। वस्तुतः अस्माकं महाविद्यालयेषु अथवा अस्माकं कक्षायां छात्राः न्यूनाः भवन्ति चेत् वयम् एवं वदामः, न्यूनाः सन्ति चेत् अपि चिन्ता नास्ति, परन्तु क्वालिटी अस्ति अस्माकं, ते उत्कृष्टाः छात्राः इति वयं कथयामः। वस्तुतः क्वालिटी निमित्तं क्वांटिटि अपेक्षते। भवन्तः यदि MBA छात्रं पृच्छन्ति तर्हि सः कथयति यद् क्वालिटी निमित्तं किञ्चित् क्वांटिटि आदौ अपेक्षते, तर्हि एव क्वालिटि भवितुम् अर्हति। दशसु एकः उत्तमः भवेत्, परन्तु शतछात्रेषु दश उत्तमाः भवितुम् अर्हन्ति। अतः क्वालिटि क्वांटिटि इति विषये अपि अस्माभिः अवधानं प्रदेयं। तर्हि अस्माकं शास्त्रे इतोपि छात्राणां वृद्धिः भवेत्, पुनश्च छात्राणां वृद्धिः भवति चेत् पठितॄणां वृद्धिः भवति चेत् तत्र शोधकर्तॄणामपि वृद्धिः भवति, तद्द्वारा संस्कृते इतोपि आधिक्येन कार्यं भवितुमर्हति। देशे सर्वत्र सम्यक् एवं प्रत्येकं प्रदेशे एवं कार्यं भवति चेत् आहत्य तत् महत् कार्यं भवितुमर्हति। अतः अस्माभिः सम्भूय अत्र प्रयत्नः करणीयः। अस्माकम् अधुना रत्नागिरिप्रदेशे उपकेन्द्रमपि आगतं, गोप्ते जोग्लेकर् महाविद्यालयः तु पूर्वम् आरभ्य अस्ति, अतः मिलित्वा वयं किञ्चित् शोधविषये अथवा संस्कृतस्य उपयुक्तता विषये किञ्चित् कार्यं कुर्मः। इतः परम् अहं किञ्चित् सिद्धतां कृत्वा आनीतवान् अस्मि, समयः अस्ति चेत् अहं किञ्चित् तत् प्रतिपादयितुम् इच्छामि, अन्यथा स्थगयामः। अवश्यं वदतु महोदय। एवम् एवं पश्यन्तु, अहम् एतादृशम् एकं विषयं भवतां पुरस्तात् उपस्थापयितुम् इच्छामि। अधुना देशे सर्वत्र स्मार्ट् सिटि इति सङ्कल्पना चलति। यदा मोदीमहोदयः प्रधानमन्त्री अभवत् तदनन्तरम् इयं सङ्कल्पना वृद्धिङ्गता। तर्हि अहम् एवं वक्तुमिच्छामि यत् स्मार्ट् सिटि इस् नाट् ए न्यू कान्सेप्ट् बट् द टर्म् इस्। वस्तुतः अयं विचारः अस्माकं सविधे नासीत् इति न, परन्तु अयं शब्दः नूतनः अस्मभ्यं। वस्तुतः अस्माकं प्राचीनग्रन्थेषु उत्तम स्मार्ट् सिटि, वस्तुतः सिटि इत्युक्ते स्मार्ट् एव आसीत् पूर्वं, पुनः तत्र सिटि भिन्नं स्मार्ट् सिटि भिन्नम् इति सङ्कल्पना एव नासीत्। सिटि स्मार्ट् एव सर्वदा, ग्रामः स्मार्ट् न, अथवा ग्रामाः अपि स्मार्ट् आसन्। एवं प्रकारेण प्राक् कल्पना अस्माकम् आसीत्, प्रत्येकं नगरस्य चिन्तनं दिग्देश कालानुगुणं क्रियते स्म। वस्तु सर्वत्रापि यत्किमपि भवन्तः कार्यं कुर्वन्ति व्यवहारे दिग्देश कालस्य अत्यन्तं महत्त्वं भवति, प्रत्येकं शास्त्रे भवति। अत्र नगररचनायां कथम् इति चेत् तत्र दिग्ज्ञानं न भवति चेत् तद् सूर्योदय सूर्यास्तादि ज्ञानं विना यदि गृहनिर्माणं भवति तर्हि सम्यक् प्रकाशस्य व्यवस्था भवतां गृहे न भवति चेत्, सम्यक् वायोः प्रवहनं कस्यां दिशि अधिकं भवति इति ज्ञानं भवतां न भवति चेत् तर्हि सम्यक् गृहनिर्माणं भवितुं नार्हति। अतः देशस्य किं महत्त्वं, यत् प्रत्येकं प्रदेशस्य किमपि भिन्नं महत्त्वं भवति। वस्तुतः समुद्रतटप्रदेशाः भवन्ति, पुनः पर्वतप्रदेशाः भवन्ति, नद्याः समीपे विद्यमानाः प्रदेशाः भवन्ति, पुनः समतलप्रदेशाः भवन्ति, एवं सर्वत्रापि समानरूपेण भवननिर्माणम् अथवा व्यवस्था चिन्तनं भवितुम् अर्हति वा? नास्ति। इदानीं वैदेशिकाः सॉफ्टवेयर उद्यमं कर्तुं भारतम् आगच्छन्ति चेत् आदौ ते किं पश्यन्ति, एयरपोर्ट् सम्यक्, अन्ताराष्ट्रियविमान तलं कुत्र अस्ति इति पश्यन्ति, अतः तद्दृष्ट्वा एव ते आगच्छन्ति। अतः अस्माभिः भिन्नभिन्न कार्यार्थं, वस्तुतः पश्यतु ट्रेडिङ्ग् इति यद् व्यापारार्थं समुद्रः अपेक्षते एव। भवन्तः पश्यन्ति अस्माकं व्यापारकेन्द्रं मुम्बै भवति, अस्माकं कोल्कत्ता भवति, मद्रास् भवति, चेन्नै भवति, तर्हि व्यापारकेन्द्रं तत्रैव वृद्धिङ्गतं भवितुमर्हति यत्र समुद्रः अस्ति, यतोहि तत्र समुद्रद्वारा अस्माभिः वस्तूनि नेतुं शक्यानि भवन्ति अन्यदेशेषु। अतः देशस्य
चिन्तनं कल्पना अस्माभिः अवश्यं करणीया, कालस्य कल्पना अपि करणीया। यतो हि भारतदेशः एतादृशः यत्र षड् ऋतवः भवन्ति, बहुत्र कुत्रचित् आतपः अधिकः, क्वचित् शैत्यम् अधिकम्, अधुना आधिक्येन आतप एव सर्वत्र अधिकः भवति, कुत्रचित् शैत्यम् अधिकं, कुत्रचित् रत्नागिरिप्रदेशे वृष्टिः अधिका, तर्हि तदनुसृत्य अस्माभिः नगरस्य निर्माणं करणीयं भवति, गृहनिर्माणं करणीयं भवति। प्राचीनकाले, इदानीं कम्पेरिसन् किञ्चित् वदामि, प्राचीनकाले नगरे मध्ये मध्ये सरोवराः भवन्ति स्म, जलस्थानानि भवन्ति स्म, तद्वारा नगरे सर्वत्र प्रत्येकं गृहे गृहेषु कूपः भवति स्म। तद् कूपे जलं कुतः आयाति इति चेत्, नगरे बहुत्र स्थानेषु सरोवराणां निर्माणं क्रियते खलु, तत्र भूमि अन्तर्गत नराणां तत्र शिरामाध्यमेन तत्र जलस्य प्रवाहः भवति अस्माकं कूपे, एवं कूपतः वयं जलं स्वीकुर्मः। अनेन अस्माकं प्राकृतिकं बैलेंस, समतोलनं यद् भवति तद् तद् रक्षितं भवति स्म। परन्तु अधुना किं संकल्पना का अस्ति, अधुनापि जलं जलं तत्र किं किं वदति, वाटर फॉर ऑल, सर्वेषां कृते जलम् इति संकल्पना नगरेषु भवति। कुत्रचित् दूरे 50 किलोमीटर दूरे एका नदी प्रवहति, ततः पाइपलाइन द्वारा जलम आगच्छति, तस्य जलस्य स्पर्शः भूमौ कुत्रापि न भवति, तत् जलं साक्षात् अस्माकं गृहे अस्माकं नलिकायाः माध्यमेन आगच्छति। परन्तु मध्ये तद् वाटर रिचार्ज इति या संकल्पना अस्माकं प्राचीना आसीत्, सा संकल्पना अधुना लुप्ता अस्ति। तद् अस्माभिः उपयुक्तं जलमपि कुत्रापि तत्र भूमौ न गच्छति, तत् अन्यत्र नगरात् बहिः कुत्रचित् प्रेषितं भवति। अनेन किं भवति, नगरे जलस्य अभावः वृद्धिङ्गतः भवति, तत्र भूमेः अधः जलमेव नास्ति इति कालान्तरे तत्र जलमेव नास्ति इति भवति। अनन्तरं बोर्वेल् कुर्वन्ति जनाः, परन्तु 50 वर्षानन्तरं तत्रापि जलं न प्राप्यते। एतादृशम् अस्माकम् अधुना स्मार्ट् सिटि इति संकल्पना अस्ति। पुनः एक्सेस्, अनन्तरं ट्रान्स्पोर्ट् इति विषये, अधुना स्मार्ट् सिटि इत्यत्र संकल्पना का इत्युक्ते, यत्र 20 किलोमीटर् पर्यन्तं 5 निमेषेषु गन्तुं शक्नुवन्ति भवन्तः, अस्माभिः तद् मेट्रो रैल् यानं भवतां कृते निर्मितं, तत्र भवतां कृते यत्किमपि आवश्यकं, 20 किलोमीटर् आगच्छन्तु, तत्र एकं माल् भवति, तत्र सर्वं लभ्यते, तद् स्वीकृत्य पुनः भवतः गृहं गच्छतु इति। परन्तु प्राचीन अस्माकं संकल्पना एवम् आसीत्, अस्माकं कृते आवश्यकवस्तूनि अस्माकं गृहस्य पार्श्वे एव यथा लभ्येरन् तथा प्रयत्नः आसीत्। अतः एक्सेसिबिलिटि, अनन्तरं मोबिलिटि, एतद् विषये अपि अस्माभिः किञ्चित् चिन्तनीयं भवति। पश्यन्तु इदानीमपि यदि भारतात् अमेरिकादेशं कोऽपि गच्छति, अनन्तरं सिग्निफिकेण्ट् भवतः सिटि, उत्तमं सुन्दरनगरिका भारतदेशस्य इति कोऽपि प्रश्नं पृच्छति चेत्, वयं कथयामः जयपुर, जयपुर इति सुन्दरी सुन्दरनगरी अस्ति, मधुरै इति नगरं सुन्दरं, पुनः मैसूर इति नगरं सुन्दरम् इति। अधुनापि 21 शतके आगत्यापि प्राक्काले निर्मितनगराण्येव सुन्दराणि सुन्दराणि इति वयम् अधुनापि वदामः। हेरिटेज् अस्माकं नगराणि इत्युक्ते जयपुर अथवा मैसूर, मधुरै इति वयं वदामः, यतोहि तत् नगरम् अस्माकं भारतीयवास्तुशास्त्रदृष्ट्या अस्माकं नगररचना अस्ति, तद् वस्तुतः स्मार्ट् अस्ति। अतः अस्माभिः स्वयं चिन्तनीयं कीदृशीं व्यवस्थां वयम् इच्छामः इति। इदानीं छात्राणां कृते एकं क्लास् वर्क् दास्यामि, तत्र पुरी नगरी पट्टण इति मया लिखितमस्ति, भवन्तः भारतदेशे विद्यमाननगराणां नामानि जानन्ति, तर्हि पुर इति पुरद्वारा पुर इति नाम यस्य नगरस्य भवति तादृशनगराणाम् आवलिं निर्मान्तु,
पुनः अत्र चैट बॉक्स मध्ये लिखन्तु ये अधिकं लिखन्ति तेषां कृते पुरस्कारः दीयते उदाहरणार्थं जयपुर इति नागपुर इति पुरा पुरी इति एव नगरी वर्तते ओडिशा प्रदेशे तद् मास्तु नगरी इति नगर इति अधुना विजयनगर इति भवति पुनः एवं बहूनि नगराणि भवन्ति तर्हि अहं न वदामि भवन्तः लिखन्तु पट्टण इति विशाखपट्टणम् इति एकं नगरमस्ति एतादृश नगराणां नामानि अत्र स्थापयन्तु तेन किञ्चित् भवतामपि भूगोलज्ञानं वर्धेत एवम् एतत् सर्वम् अधुना समयाभावात् अहं न कथयामि वस्तुतः राजधानी कीदृशी भवेत् पुनः पश्यन्तु कूर्मपृष्ठा मार्गभूमिः कार्या एतद् सिम्पल् एतत् तत्त्वमस्ति मार्गनिर्माणस्य एतस्य अवलम्बनं कुर्मः चेत् मार्गाः रक्षिताः भवन्ति सर्वदा कूर्मः कूर्मस्य पृष्ठभागः यथा भवति तथा मार्गाः निर्मातव्याः इति अस्माकं शुक्रनीतौ उक्तं परन्तु तस्य अवलम्बनं वयं न कुर्मः अधुनापि न कुर्मः कुर्यान् मार्गान् पार्श्वखातान् निर्गमार्थं जलस्य च एवं प्राक्काले एव जलनलिकानां व्यवस्था कथं भवेदिति विषये अपि चिन्तनं कृतम् अत्र पश्यतु राजमार्गस्य चिन्तनं कृतमस्ति पन्थानश्च विशुध्यन्ति सोमसूर्यांशु मारुतैः पश्यतु हैवे कन्स्ट्रक्षन् शुड् बि एक्स्पाण्डेड् एवं महामार्गः भवेत् किमर्थम् इत्युक्ते तत्र सूर्यस्य प्रकाशः वायुः अनन्तरं सूर्यप्रकाशः अनन्तरं वायोः तत्र सम्यक् प्रवहनं भवतु इति धिया अनन्तरं चन्द्रस्य रश्मिः अपि तत्र व्यवस्थितरूपेण पततु इति धिया तत्र पन्थानश्च विशुध्यन्ति सोमसूर्यांशु मारुतैः इति अस्माकं शास्त्रज्ञैः उक्तं तथा तस्य अवलम्बनं तु अधुना अस्माभिः क्रियमाणं दृश्यते अतः तद् योग्यम् एवं सर्वतो भद्र इति वास्तुप्रकारः तांजोर् इति नगरम् एतदस्ति पश्यन्तु तञ्जावूर् इति तम् इति मन्दिरमस्ति तञ्जोर् नगरे बृहदीश्वरमन्दिरं वस्तुतः पुराकाले नगरं कथम् इति ज्ञातव्यं चेत् तस्य मन्दिरं द्रष्टव्यमासीत् नाम मन्दिरं यदि सर्वतो भद्रं चेत् नगरमपि सर्वतो भद्रं भवति सर्वतो भद्रं नाम सर्वतः सर्वदिक्तः सर्वस्मानपि भद्रम् इति सर्वासु अपि दिक्षु भद्रम् इति शुभम् इति अर्थे अयं प्रयोगः पद्मक इति पश्यन्तु भवन्तः यादृशं भवनमिच्छन्ति यादृशं नगरमिच्छन्ति तादृशी सङ्कल्पना तादृशं स्केच् अथवा मैप इति यदुच्यते तद् अस्माकं पुराकाले आसीत् एवं फोर्ट् इत्यादि दुर्गनिर्माणे पद्मक इति प्रकारः पश्यन्तु समुद्रतीरे रत्नागिरि वस्तुतः एवम् अस्ति तर्हि कार्मुक इति धनुः तत्र धनुराकारकम् इदं नगरं भवति एतादृशं नगरं भवतु इति चतुर्मुख इति एतत् पश्यतु एकं भवनम् एतादृशं भवनम् अपि भवति भवनसदृशं नगरमपि भवति एवं पश्यतु अधुना भारते भवति न वा परन्तु विदेशेषु एवं 15-minute सिटि इति एकं कान्सेप्ट् आरब्धम् एतद् अस्माकं प्राचीनसङ्कल्पना एव सर्वमपि 15-minute लभ्येत भवतः शाला अपि तत्र पार्श्वे भवेत् हास्पिटल् वैद्यालयः अपि पार्श्वे एव भवेत् पुनः भोजनगृहमपि पार्श्वे भवेत् क्रीडाङ्गणमपि पार्श्वे भवेत् सर्वं 15-minute भवेत् अनेन वातावरणमपि शुद्धं भवति कलुषितं कालुष्यं न भवति पुनः जनानां व्यायामः अपि भवति अधिकं वाहनेन गमनागमनमपि न भवति एतादृश प्रयोजनानि अस्य बहूनि सन्ति एतत् पश्यन्तु एतदेकं पश्यन्ति चेदेव ज्ञातुम् अर्हन्ति भवन्तः मया किमपि व्याख्यातव्यं नास्ति अत्र हौ एन् ऐडियल् स्मार्ट् सिटि शुड् बि पश्यतु अत्र अधुना अस्माकम् एवं परिस्थितिः अत्र वामपार्श्वे चित्रमस्ति तथा वाकिङ्ग् इति अत्यन्तं न्यूनं सैक्लिङ्ग् इति ततोपि न्यूनं ततोपि किञ्चित् अधिकं सैक्लिङ्ग् पब्लिक् ट्रान्स्पोर्ट् अनन्तरं प्रैवेट् कार्स् इति आधिक्येन अस्माभिः उपयुज्यते परन्तु कथं वस्तुतः स्मार्ट् सिटि भवेत्
इत्युक्ते पादभ्यां गमनम् आधिक्येन पुनः प्राइवेट कार उपयोगः न्यूनः भवेत् पब्लिक ट्रांसपोर्ट साइक्लिंग अपि साइकल यानेन गमनम् अपि अधिकं भवतु इति आधुनिकाः कथयन्ति एतत् चार्ट मया न निर्मितम् आधुनिकैः विज्ञानिभिः एतत् कथ्यते यत् एतादृशम् अस्माकं नगरं भवेत् इति तर्हि अस्माभिः एतदर्थं यत्नः करणीयः प्रयत्नः करणीयः पुनः वृक्षायुर्वेद इति विषयः तद् अहम् अद्य न वदामि यतो हि अधुना समयः समाप्तः पुनः कदाचित् वृक्षायुर्वेदविषये चिन्तनं कुर्मः चर्चां कुर्मः अहमत्रैव अधुना स्थगयामि महान् आनन्दः मया समयः स्वीकृतः अधिकः तदर्थं क्षमां याचे तत्र मह्यम् एतादृशम् अवकाशं दत्तवद्भ्यः आयोजकेभ्यः अहं धन्यवादान् वितनोमि यदत्र यद्यत्र सौष्ठवं किञ्चित् तद् गुरोरेव मे नहि यद्यत्र असौष्ठवं किञ्चित् तद् ममैव गुरोर्नहि जयतु संस्कृतं जयतु भारतम्